अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच, शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः, नासां वैवस्वतः पातु मुखं मे भास्करः सदा, स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः, स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः, वक्षः पातु यं भ्राता कुच्छिं पात्वसितस्तथा, नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा, उरु ममान्तकः पातु यमो जानुयुगं तथा, पादौ मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री शनिग्रहपञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः स्नः प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनामस्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय। सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यं भ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री शनिग्रह पञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः शनिः प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमे दिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यं भ्राता कुच्छिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री शनिग्रहपञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः स्नः प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमे दिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यं भ्राता कुच्छिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री शनिग्रहपञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः स्नहि प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः। सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यं भ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री शनिग्रह पञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः स्नः प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधामगमे दिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यं भ्राता कुच्छिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री शनिग्रह पञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः शनिः प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे। कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यं भ्राता कुच्छिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री शनिग्रहपञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः स्नः प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यं भ्राता कुच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री शनिग्रहपञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः स्नः प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ श्री शनिवज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटी गृघ्रस्थितास्क्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः, नासां वैवस्वतः पातु मुखं मे भास्करः सदा, स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः, स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः, वक्षः पातु यं भ्राता कुच्छिं पात्वसितस्तथा, नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा, उरु ममान्तकः पातु यमो जानुयुगं तथा, पादौ मन्दगतिः पातु सर्वाङ्गः पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य च, न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री शनिग्रह पञ्चरत्नस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। ज्वालोर्धमुकुटाभासं नीलगृघ्नरथावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम्। ॐ कालरूपाय विद्महे वाराधीपाय धीमहि तन्नः स्नः प्रचोदयात्। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परं परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्।